हिमपात यद्यपि अस्ति वातावरणं शीतं भवति तथापि संस्कृतस्य वातावरणं इदानीमपि निरुपद्रवं तिष्ठति एवं यथा भाषा अस्ति एषा भाषा पञ्चसहस्राधिकवर्षेभ्यः पूर्वं भाषिता अस्ति इदानीमपि भाषिता भवन्तः अपि भाषितुं शक्नुवन्ति तस्मिन् समये ये वर्णाः तत्र आसन् ते वर्णाः इदानीमपि भवताम् अस्माकं मुखतः बहिरागच्छन्ति त एव वर्णाः स्वरूपं तदेव स्वरूपं वर्णाः एवमपि अस्माकम् अवगमने क्लेशः नास्ति यवनभाषा अस्ति यवनभाषायाः सर्वेषां वर्णानाम् उच्चारणं किम् आसीत् इति यवनाः अपि न जानन्ति इदानीन्तने यवनाः न जानन्ति क्रिस्तोः पश्चात् तृतीयशतके कोऽपि उच्चारणम् उक्तवान् तदेव उच्चारणं पुनः एव परिष्कृतमस्ति तदेव वयं जानीमः लातीनभाषायाः वर्णानाम् उच्चारणं मौलिकं यदासीत् तद् उच्चारणम् इदानीम् अपि नास्ति आङ्ग्लभाषायाः जन्म केवलं कति वर्षेभ्यः पूर्वं जातमिति भवन्तः जानन्ति वा पञ्चषट्शतवर्षेभ्यः पूर्वम् इति वयं वदामः इदानीं तदानीन्तन आङ्ग्लभाषारूपं सर्वमपि नास्ति शेक्स्पियर् महोदयस्य उच्चारणम् अस्माकम् इदानीन्तन उच्चारणात् भिन्नं भवन्तः जानन्ति परन्तु संस्कृतस्य अयुतासिकवर्षेभ्यः दशसहस्रवर्षेभ्यः पूर्वमेव संस्कृतम् आसीत् इदानीमपि तस्य संस्कृतस्य एकैकस्य वर्णस्य उच्चारणं वयं जानीमः वयमपि कुर्मः एतदेव संस्कृतस्य एकं महत्त्वं पुनः भाषाः जीवन्ति परन्तु कियत्कालं भाषाः जीवन्ति कियत्कालं वर्षशतानि जीवन्ति संशयः नास्ति परन्तु एकैकस्मिन् शतके रूपपरिवर्तनं भवति इदानीं तु आङ्ग्लभाषायाः रूपपरिवर्तनं शीघ्रं भवति एवञ्च रूपपरिवर्तनमेव जीवितं वा भाषायाः रूपपरिवर्तनमेव जीवितं वा एवञ्च परिवर्तनमेव जीवितं चेञ्ज् इस् लैफ् परिवर्तनमेव जीवितम् इति कथयितुं वयं शक्नुमो वा न वा परिवर्तनमेव जीवितं न परिवर्तनावश्यकं कुत्र परिवर्तनावश्यकं अनुगुणं परिवर्तनं जीवनस्य अनुगुणं परिवर्तनं तद् अभिलषितमस्ति परन्तु परिवर्तनं भवति तेन परिवर्तनेन स्वयमपि नष्टं भवति तर्हि तादृशं परिवर्तनं न केनापि अभिलषितम् अन्य भाषायाः विषये तर्हि भाषा यदि पञ्चशतं वर्षमतीत्य ततः परं नश्यति तर्हि तस्याः भाषायाः मरणमेव अस्ति एवं न परन्तु संस्कृतमिदानीमपि जीवति वयमपि संस्कृतं वदामः अस्माकं क्लेशः नास्ति एवं केचित् इदानीं पृष्टवन्तः पूर्वं संस्कृतभाषायाः जीवितं कदा आरब्धं कदा संस्कृतं सञ्जातं वयं न जानीमः
वयं न जानीमः चिन्ता नास्ति तद्विषये यदि अत्यन्तं प्राचीने काले भाषा जाता तर्हि तस्याः भाषायाः उत्पत्तिः कस्मिन् काले सञ्जाता इति अस्माभिः ज्ञातव्यं वा ज्ञातुं शक्यं वा यत्नं करिष्यामः गवेषकाः अनुसन्धायकाः रिसर्चेस् मे वयं सन्ति परन्तु तैः यद्दृष्टं तत्सर्वं सत्यमिति वयं जानीमो वा अति प्राचीन का यद संजात मनुष्य से जन्म कदा अभवत इधानी में कैचि वदी स काल वदी पुरातन काले कैचि काले उतवंत तत्सर्व सत्यम इधानी निर्णय भूमे है उत्पत्ति कथम जाता वैं जानीमो वैं न जानीम भूमि कस्मिन् काले भूमि जाता वैं जानीम वैज्ञानिक जानती वा वैज्ञानिकाः सिद्धान्तान् अवधारयन्ति ते सिद्धान्ताः एकस्मिन् काले उक्ताः सिद्धान्ताः पश्चात् काले अन्यैः प्रतिषिद्धाः भवन्ति विज्ञानक्षेत्रेपि एकः सिद्धान्तः आगच्छति ततः परं तस्य सिद्धान्तस्य नाशः भवति कं चिन्ता तत् केचित् पृष्टवन्तः किन्तु धर्मस्य उत्पत्तिः कदा आसीत् हिन्दूधर्मस्य कः आचार्यः आसीत् हिन्दूधर्मस्य ग्रन्थः कः आसीत् कस्मादेव चिन्ता अस्ति अन्येषां न आत्मनः परन्तु अन्येषां तारतम्येन वयं चिन्तयामः एवं तर्हि अन्येषां तारतम्येन चिन्तनम् आवश्यकं वा चिन्तनम् आवश्यकम् इति प्रगतिः आवश्यकी तर्हि चिन्तनम् आवश्यकम् सर्वमपि इतरेषां प्रमाणेन चिन्तनीयम् इत्यस्ति वा यत् प्रमाणं भवतां हस्ते अन्ये प्रयच्छन्ति तेन प्रमाणेनैव वयं द्रक्ष्यामः इत्यस्ति वा यदि हिन्दूधर्मस्य हिन्दूधर्मस्य सत्यत्वं स्थापनीयं तर्हि हिन्दूधर्मस्य वास्तविकत्वं साधनीयं तर्हि हिन्दूधर्मस्य क्रिस्तुधर्मानुसारेण प्रमाणेन क्रैस्तवधर्मदत्तेन प्रमाणेन अथवा इस्लामधर्मदत्तेन प्रमाणेन वा साधनीयमित्यस्ति वा नैव अस्माकं प्रमाणेन वयं चिन्तयामः वयं वदामः हिन्दूधर्मस्य एकः आचार्यः न बहवः आचार्यः ते आचार्याः कस्मिन् काले जाताः अत्यन्तं प्राचीने काले अपि जाताः ततः परमपि नूतनाः आचार्याः आगताः तैः आचार्यैः तत्र संशोधनं कृतं समाजः अग्रे गच्छति समाजस्य प्रगत्यनुसारेण नूतनाः आचार्याः आगताः ते आचार्याः तत्र परिष्कारं कृतवन्तः कियत्कालम् एवं भवति यावत् जनाः भविष्यन्ति यावत् लोकः भविष्यति तावत्कालम् अस्माकम् आचार्याः चिन्ताशीलाः भविष्यन्ति अत एव विवेकानन्दः स्वामी अत्र आगत्य हिन्दूधर्मस्य प्राधान्यम् उक्तवान् एवं द मदर् आफ् ओल् रिलिजियन्स् I am standing here as the representative of the mother of all religions, Sautta Vandasmin Navasari. Asmin Nagare Sikwa. Yama Eva Asti. Yama Jataha. Yaka Eva Acharya Hidna Asti. Behavaha Acharya. Yama Acharya Ha Kingur Vanti Bhavadam Pramanavatam Gima Vyastiva. धर्मस्य प्रमाणपत्रं हिन्दूधर्मस्य प्रमाणपत्रं किं प्रमाणपत्रम् एवञ्च एकेन दत्तं प्रमाणपत्रं न एकेन संस्थापितः धर्मः न परम्परया मनीषिभिः साधुभिः सज्जनैः स्थापितः धर्मः परिपोषितः धर्मः तत्र एक एव ग्रन्थः न प्रमाणम् अस्माकं वयं वदामः वेदोऽखिलो धर्ममूलं कस्मात् वयमेवं वदामः प्राचीने काले वेदः उत्पन्नः
तस्मिन् काले वेदस्य ज्ञानस्य तत्र सर्वस्यापि ज्ञानस्य तत्र आरम्भः इति कृत्वा यस्मिन् काले वेदाः उत्पन्नाः तस्मिन् काले वेदः अस्माकं प्रमाणम् इदानीमपि वेदः वेदः इत्युक्ते वयं वदामः त्रैगुण्यविषया वेदाः वेदेषु त्रयः अपि गुणाः सन्ति इदानीमपि लोके विद्यमानेषु सर्वेषु अपि ज्ञानेषु त्रयः गुणाः सन्ति सात्विकाः गुणाः सन्ति राजसाः गुणाः सन्ति तामसाः अपि गुणाः सन्ति एव अस्माकं वेदेषु अपि एवं त्रयः गुणाः सन्ति त्रैगुण्यविषया वेदाः एवम् आचार्यः किम् उक्तवान् यदि ज्ञानमस्ति तर्हि ज्ञानं सम्यक् ज्ञानमपि भवति राजसज्ञानमपि भवति तामसज्ञानमपि भवति एतत् अस्माभिः किम् आश्रयणीयम् इदानीम् अस्माकम् आणविकविज्ञानमस्ति विज्ञानं भवति वा न वा सैन्स् भवति वा न वा अणुविज्ञानं विज्ञानं वा न वा अणुविज्ञानं विज्ञानमेव भवति अणुविज्ञानस्य प्रयोजनं किम् अणुविज्ञानेन किं क्रियते अणुविज्ञानम् अस्ति इति कारणेन इदानीं वयं तत्र वैद्युतीं प्राप्य प्रकाशे इदानीं तिष्ठामः न यस्मिन् अवसरे सर्वत्र शैत्यं भवति तस्मिन् अवसरे शैत्यस्य अवनयनः इदानीं किम् आवश्यकं वैद्युती विद्युच्छक्तिः विद्युत् न विद्युत् कथं लभ्यते अणुशक्तिद्वारा लभ्यते चिन्ता नास्ति अणुशक्तिद्वारा अन्यथापि लभ्यते परन्तु अणुशक्तिद्वारा अपि अस्माभिः विद्युत् लभ्यते चिन्ता नास्ति एवञ्च प्रयोजनमस्ति परन्तु अणुशक्तिः अस्ति इति इत्यनेन अणुबोम्बस्य निर्माणं कथं सञ्जातम् अणुविज्ञानेन एव न आणविकविज्ञानेन तेन किं भवति बहूनां नाशः हिरोषिमायां किं सञ्जातं नागसाखी जनपदे किं सञ्जातं कति जनाः तत्र मारिताः कति बिम्बस्य स्फोटनेन कति जनाः हताः तत्र एवञ्च तत्र तामसः अंशः अस्ति वा न वा तामसः अंशः अपि अस्ति अस्माकं सर्वेषाम् उपयोगाय भवति इति वयं वदामः तत्र सात्विकशक्तिः सर्व अपि चालयितुं शक्तिः अस्ति चालकशक्तिः कस्य अस्ति रजोगुणस्य अस्ति एवं यन्त्रं चालयामः एवं तर्हि का शक्तिः तत्र राजसशक्तिः वयं सर्वं कार्यं कुर्मः अस्माकं शक्तिः का भवति राजसशक्तिः भवति एवञ्च वयम् अपि मनुष्याः अपि त्रिगुणस्य आश्रयः एवञ्च अस्माकं हृदयेपि तद्वदस्माकं शरीरेपि त्रयः गुणाः सन्ति सत्त्वं रजः तमः त्रयः गुणाः एवञ्च ये त्रयः गुणाः सन्ति तर्हि किमस्माभिः करणीयं किमस्माभिः अभिलषितं सम्पूर्णतया त्रीन् गुणानपि त्यक्त्वा जीविष्यामि इति वा एवं न एवं तर्हि तामसगुणः अत्यन्तम् अभिनन्दनीयः नास्ति त्याज्यः अस्ति तामसगुणः वयं यत्नं कुर्मः अत एव भगवान् उक्तवान् निस्त्रैगुण्यो भवाधुना गुणत्रयमपि अस्माकम् आवश्यकमिति चिन्तां त्यक्त्वा एवञ्च सर्वमपि अस्माकं नैव त्रयमपि नैव आवश्यकम् एवं तर्हि किं चिन्तयामः वयं यदि त्रीण्यपि न भवन्तु तर्हि द्वयमस्ति तदानीं द्वन्द्वम् आवश्यकं गुणद्वयम् एवं तर्हि गुणद्वयं किं रजोगुणः सत्त्वगुणः एवञ्च किञ्चित् कालानन्तरं रजोगुणमपि त्यक्त्वा सत्त्वगुणं प्राप्स्यामः सात्विकः कस्मिन् काले अस्माकं मोक्षः अभिप्रेतः तर्हि वयं सात्विकाः भवेम परन्तु सर्वथा वयं सात्विकाः न भवेम अस्मासु रजोगुणः आवश्यकः रजोगुणः अस्ति चेदेव वयं कार्ये निरताः भवेम
अन्यथा न धर्मज्ञानम सात्विकम कर्मज्ञानम राजसम तिमिरांधम तामसम। धर्मज्ञानम सात्विकम कर्मज्ञानम राजसम तिमिरांधम तामसम एव आचार्याः उपदिष्टवन्तः एवमेव अस्माकं स्थितिः। तत्र किं त्याज्यं यद्यत् नीचं भवति तत्तत् त्याज्यम्। अस्माकं मनसि त्रयः गुणाः, शरीरे त्रयः गुणाः एव न, एवञ्च मनसः गुणेषु एकैकं त्यक्त्वा त्यक्त्वा एवञ्च तमोगुणं त्यक्त्वा उपरि गच्छामः। एवञ्च त्रयः स्तराः सन्ति तर्हि अधस्तात् यः स्तरः अस्ति तामसस्तरः, एवञ्च केचित् जनाः तामसस्तरे एव तिष्ठन्ति अधिकतया। निद्रालस्ये मोहरागौ मैथुनं चौर्य एव च एते गुणाः तामसस्य। तामसस्य गुणाः के? निद्रालस्ये निद्रा आलस्यं मोहः रागः मैथुनं चौर्यम्। एवञ्च एतादृशकर्मसु ये निरताः भवन्ति अधिकतया ते तामसाः। परन्तु के राजसाः भवन्ति? अहं कर्तास्मि, अहं भोक्तास्मि, अहं भक्ताभिमानवान्। एते गुणाः राजसस्य, राजसस्य गुणाः अहं कर्ता, अहमेव करोमि। लोके यद्यत् क्रियते तस्य सर्वस्यापि कर्ता अहम्। अहं वाक्कदा, अहमेव वदिष्यामि, अन्ये सर्वे माम् अनु मामनुकार्यं कुर्वन्तु, मदुक्तं कार्यं कुर्वन्तु इति ये विचारयन्ति ते राजस। एवम् अहं कर्ता, अहं भोक्ता, अहं वाक्कदा, अहमभिमानी, तादृशचिन्ता यस्य अस्ति स एव राजसः। तस्य गुणः रजोगुणः। सत्त्वगुणस्तु एवं धर्म एव चिन्ता अस्ति तस्य, ज्ञानमेव तस्य परमं प्रसादं, केवलज्ञानं। तादृशी अवस्था अत्यन्तं क्लेशेनैव प्राप्यते। तादृशी अवस्था तर्हि तस्मिन् अवसरे वने सन्यासी इव वासः एव उचितः। तादृशी अवस्था तत्तु तृतीयस्तरः। प्रथमस्तरः तामसस्तरः, द्वितीयस्तरः राजसस्तरः, तृतीयस्तरः उच्चतमस्तरः तृतीयः। एवञ्च प्रथमस्तरात् क्रमेण क्रमेण ऊर्ध्वं गत्वा राजसस्तरे तिष्ठामः, तदनन्तरं सात्विकस्तरे भविष्यामः। एवमेव अस्माकम् इच्छा एवं भवति, एवमेव कर्तव्यमिति अस्माकम् आचार्याः उपदिशन्ति। एवमेव क्रमेण एवम् अस्माकं स्तरस्य उच्चकर्म, स्तरस्य वर्धनक्रमेण एवमेव आचार्याः उपदिष्टवन्तः। पुनः एवं तर्हि मनुष्यजीविते कथं भवितुमर्हति? धर्मानुसारी जीवितम् एव उचितम्। सर्वं कर्म, अस्माकं कर्म यत् कर्म अस्ति तत्सर्वं धर्मानुसारेण करणीयं। कः धर्मः? धर्मः कः इत्यत्र सर्वेषां ज्ञाने क्लेशः अस्ति, आचार्याः जानन्ति। अतः आचार्याः उक्तवन्तः धर्मः इत्युक्ते धारणाद्धर्म इत्याहुः। धर्मो धारयते प्रजाः, जनानां धारणं जनानां परस्परद्रोहं विना जीवनं येन सम्भवति, येन कर्मणा सम्भवति तत्तत् कर्म सर्वमपि धर्मः। कर्मैव धर्मः, परन्तु कीदृशं कर्म? येन कर्मणा सर्वेषां जीविनां, न केवलं मनुष्याणां, सर्वेषां जीविनां जीवनं सुखमयं भवति। सर्वेपि परस्पर दोषपरिहारेण,
परस्पर द्रोह परिहारेण यथा जीवन्ति तथा करणीयं तदर्थं यद्यद् वयं कुर्मः तत् सर्वं धर्म इत्यभिधीयते एवञ्च समाजस्य न केवलं मनुष्यसमाजस्य लोके विद्यमानानां सर्वेषां प्राणिनां समाजस्य यथावदवस्थानं सुखेन अवस्थानं तदर्थं यद् आवश्यकं तत् सर्वं धर्म धर्मानुसारेण जीवितं धर्म एव मुख्यम् एतदेव अस्माकं सनातनधर्मस्य हिन्दुधर्मस्य परमं तत्त्वं धर्मानुसारि जीवितम् अतः किम् अतः वयम् उक्तवन्तः सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामया सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् अस्माकं सिद्धान्तम् एवं तर्हि किमस्ति अस्माकम् एवं तर्हि एकः एव देवः अस्ति वा अहं वदामि मम ईश्वरः एषः अवरः वदति मम ईश्वरः एषः मम ईश्वरस्यैव भजनेन भवतां मोक्षः उपविशति रक्षा भवतां रक्षा मम ईश्वरेण हिन्दूधर्मः न वदति एवं वदति कः वदति अन्ये धर्माः सन्ति तस्य जनाः तस्य स्थापकाः हिन्दूधर्मस्य स्थापकः नास्ति कालक्रमेण स्वयमेव जातः धर्मः तत्र आचार्याः सन्ति आचार्याः सिद्धान्तान् उक्तवन्तः आचार्याः ते सिद्धान्ताः अस्माभिः ज्ञातव्याः के ते सिद्धान्ताः एकं सत् वस्तु सत् वस्तुतः एकमेव सत् रियल् थिङ्ग् देर् इस् ओन्ली वन् रियालिटि वन् थिङ्ग् एकं सत् परन्तु जनाः कीदृशाः सत्यम् एकमेव भवति परन्तु जनाः विविधरीत्या पश्यन्ति दोषः कस्य अस्माकं दृष्टिदोषः इदानीम् एकं पुष्पमस्ति पुष्पं दृष्ट्वा कश्चन वदति एवञ्च रोजपुष्पमस्ति शतपत्रं पुष्पं रोजपुष्पं रोजपुष्पं दृष्ट्वा कश्चित् वदति किं वदति अतीवसुन्दरः वर्ण स पश्यति अपरः वदति अतीवसुन्दरः गन्धः मनोहरः मनं मम मनः हरति तस्य गन्धः अत्यन्तं सुगन्धिपुष्पम् अपरः एवं सर्वं सर्वे वदन्ति परन्तु एकः वदति एतदहं गृहीतुं प्रयत्नं करोमि तर्हि कण्टकेन मम हस्ते कण्टकेन पीडा भविष्यति एवञ्च कण्टकमेव सवश्यति अन्यस्थलं न उच्यते भो तत्र कण्टकमस्ति कण्टकमस्ति एवञ्च सर्वे एवमेव भवन्ति सर्वे एकमेव वस्तु सम्यक् न पश्यन्ति एकम् अंशं पश्यन्ति तदेव सत्यमिति चिन्तयन्ति एवमेव अन्यधर्मे ये जनाः सन्ति ते एवमेव कुर्वन्ति एकम् अंशं पश्यन्ति तदेव सत्यमिति चिन्तयन्ति परन्तु वयं कथम् एकं स विप्राः बहुधा वदन्ति विप्राः विविधं ये जानन्ति ते विप्राः विविधं ये जानन्ति ते विप्राः एवञ्च विविधरीत्या ते पश्यन्ति अतः विविधं वदन्ति परन्तु सत्यम् एकमेव तादृशस्य सत्यस्य प्राप्तिः एव अस्माभिः अभिलषितमस्ति परन्तु विविधरीत्या एवञ्च एक एव मार्गः इति नास्ति शिकागोपर्यन्तम् आगमनीयं तर्हि शिकागोपर्यन्तम् एकेनैव मार्गेण एकेनैव यानेन विमानयानेनैव शिकागोपर्यन्तम् आगन्तव्यं नास्ति एवञ्च तत्र राजमार्गेण आगन्तुं शक्यते विमानेनैव न एवञ्च कार्यानेन आगन्तुं शक्नुमः एवञ्च दक्षिणतः एकः मार्गः उत्तरतः अपरः मार्गः एवञ्च बहुविधमार्गैः एकं स्थानं प्राप्तुं शक्यते अतः भवतः मार्गः एष एव इति वयं न वदामः भवतां मार्गाः विभिन्नाः भवन्तु परन्तु लक्ष्यमेकं भवतां यत् लक्ष्यमस्ति तदेव अस्माकमपि लक्ष्यं भवतां
एकः ईश्वरः अस्ति अस्माकमपि एकः ईश्वरः एवञ्च भवताम् ईश्वरः अस्माकम् ईश्वरः न इति वयं न वदामः ते अहं वदन्ति अतः भवन्तः किं कुर्वन्तु ते वदन्ति भवताम् ईश्वरः वस्तुतः ईश्वरः न अतः भवन्तः भवताम् ईश्वरं त्यक्त्वा अथवा भवताम् ईश्वरान् त्यक्त्वा अस्माकम् ईश्वरं शरणं भज ते वदन्ति न अस्माकम् ईश्वरं भवतां शरणं भवतु एवञ्च एवमेव ते वदन्ति वयमेव न वदामः हिन्दूधर्मे न कोऽपि एवं वदति एवं वा पुनः वयं किं वदामः पुनः वयं वदामः आत्मवत् सर्वभूतेषु वयं वदामः सर्वाणि भूतानि आत्मवत् द्रष्टव्यानि अहम् इत्येव अन्येषु प्राणिषु न केवलं मनुष्येषु मनुष्येषु अपि अन्यः अस्माकं समीपे अस्ति तर्हि प्रतिदेशजनः प्रतिवेशिजनः इति न अहमेव सः अहमेव यतः मम हृदये यः ईश्वरः ईश्वरसर्वभूतानां हृद्देशेर्दुरतिष्ठति इति आचार्यः श्रीकृष्णः तत्र श्रीकृष्णः अर्जुनं प्रति उक्तवान् एवं न सर्वभूतानां हृद्देशे ईश्वरः तिष्ठति एवञ्च सर्वेषाम् ईश्वरः अस्ति हृदये एवं सर्वेषां जीवः ईश्वरः अतः मम यः ईश्वरः मम हृदये अस्ति स एव ईश्वरः मम शत्रोः अपि हृदये अस्ति अतः समशत्रौ च मित्रे च इत्युक्तं शत्रौ च मित्रे च समः भवतु समः भवतु एवञ्च समदृष्टिः सर्वत्र समदृष्टिः अस्तु अतः आत्मवत् स्वयमिव अन्यान् अपि पश्यन्तु इति अस्माकम् उपदेशः पुनः कथं मातृवत्परदारेषु अन्यस्य भार्या कथं द्रष्टव्या स्वस्य माता इव आदरेण द्रष्टव्या न तु स्वस्य भार्या इति अन्यस्य भार्या न द्रष्टव्या अन्यस्य भार्या तर्हि स्वस्य माता इव सा द्रष्टव्या अन्यस्य धनं तर्हि परद्रव्येषु लोष्ठवत् लोष्ठमस्ति मृत्समूहः मृत्पिण्डमस्ति मृत्पिण्डमिव एव अस्माकं गमनावसरे मार्गमध्ये मृत्पिण्डं वयं पश्यामः तर्हि एव एतत् मृत्पिण्डं मम अस्तु इति स्वीकृत्य कोशे स्थापयन्ति वा कश्चित् कश्चित् कोशे स्थापयति वा नैव अतः अन्यस्य धनं तत्र तिष्ठति तर्हि लोष्ठमिव तद्धनमपि परद्रविणं लोष्ठमिव द्रष्टव्यं स्वीकृत्य न गन्तव्यं स्वकीयं कृत्वा केनापि न गन्तव्यं परद्रव्येषु लोष्ठवत् अस्माकं सिद्धान्तः पुनः कर्म कर्तव्यं यावज्जीवं कर्म कर्तव्यं कर्मसिद्धान्तः भारतीयानाम् अत्यन्तं समादरणीयसिद्धान्तः कर्म यावत् वयं जीवामः तावत्कालं कर्म विना जीवितुं न शक्नुमः कर्म कर्तव्यम् एवञ्च कर्मणः फलमेव अस्माकं देवाः भवन्ति ईश्वरस्य अवताराः ये अवताराः वर्ण्यन्ते ते अवताराः अपि कर्मसिद्धान्तस्य अनुसारेणैव जीवन्ति एवं एवञ्च कर्मणः फलं सर्वैरपि अनुभोक्तव्यम् एवञ्च सत्कर्म वयं कुर्मः करिष्यामः तर्हि सद्बलं भविष्यति दुष्कर्म करिष्यामः तर्हि दुष्बलं भविष्यति एतदेव अस्माकं धर्मः पाठयति कस्मात् पाठयति सत्यं वा असत्यं वा इति न फलं वयं पश्यामः तर्हि इदानीं केचित् मां प्रति पृच्छन्ति एषा यशिरस्यापि नाम उक्त्वा मां प्रति पृच्छन्ति एष जीवितकाले इदानीमपि इतः परं न किमपि कर्म कृतवान् सर्वेभ्यः उत्कोचधनं स्वीकृतवान् ब्रैब् स्वीकृतवान् एवञ्च सत्पुरुषाणां द्रोहं कृतवान्
एवं इदानी अभी सह सम्यक् जीवति भोगवस्तूनि स्वीकृत्य जीवति एवं तर्हि कुत्र तादृशं बलमस्ति एवं पृच्छन्ति परन्तु तत्र अस्माकं सिद्धान्तः कः अस्ति अत एव पुनर्जन्मसिद्धान्तः अपि अस्माभिः आविष्कृतः अत एव कर्मसिद्धान्तस्य प्रयोजनं लक्ष्यमेतत् सर्वे जनाः परस्परं द्रोहं विना जीवन्तु एवञ्च कर्म कुर्वन्तु कर्म इतरस्य द्रोहाय न भवतु इति उद्देश्येन कर्मसिद्धान्तः आविष्कृतः यदि कर्मसिद्धान्तः अस्ति तर्हि यदि कश्चित् इदानीं सत्कर्माण्येव कृतवान् इदानीमपि सः क्लेशः अनुभवति एवं तर्हि भवताम् ईश्वरः एवञ्च तस्य कृते एवं क्लेशानेव ददाति वा तदानीं वयं वदामः किम् अस्य अस्मिन् जन्मनि तेन कृतानां पापानाम् इदानीं तस्मिन् प्रभावः न एतस्मिन् कर्मणि सः सत्कर्माण्येव कृतवान् परन्तु पूर्वस्मिन् कर्मणि एतेन अपराधः कृतः अतः तेषां दण्डः इदानीम् अनुभूयते एवं तत्र सिद्धान्तस्य तत्र द्रष्टव्यं कार्यकारणसिद्धान्तः मोस्ट् सैण्टिफिक् सिद्धान्तः युक्तिः युक्त्या वयं स्थापयामः परन्तु युक्तिस्थापनाय पुनर्जन्मनः कथनम् आवश्यकमस्ति अतः वयं पुनर्जन्मसिद्धान्तमपि स्थापितवन्तः अत एव हिन्दूधर्मे पुनर्जन्मसिद्धान्तः अपि अस्ति कर्मसिद्धान्तः अस्ति पुनर्जन्मसिद्धान्तः अस्ति सत्कर्म करणीयं दुष्कर्म करणीयं सत्कर्मणः फलं भवन्तः सम्यक् अनुभविष्यन्ति दुष्कर्मणः फलं तु दोषाय अतः दुष्कर्म न कर्तव्यं सत्कर्मैव कर्तव्यम् इति सिद्धान्तः एतादृशरीत्या अस्माकं धर्मविषयं कृत्वा अत्र समापयामि नमस्कारः हरिः ओम्